वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व. ನಮಃ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಿಂದ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೆ ನಾವು ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರದೊಂದಿಗೆ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ ಸುಸ್ವಾಗತ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ನಮ್ಮ ಬಂಧು ಬಾಂಧವರು ಮಿತ್ರರು ಎಲ್ಲರಿಂದ ಕೂಡಿದಂಥವರಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಧನ್ಯರಾಗೋಣ. ತಾಯಿಯ ಶ್ರೀನಿವಾಸ ದೇವರ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗೋಣ. ಪಾಂಚರಾತ್ರಾಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಅರ್ಚಕ ವರೇಣ್ಯರು ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಹಾಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಬಂದ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸ್ತಕ್ಕಂಥದ್ದು. ಆ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹವಾಚನ ಕಾರ್ಯಕ್ರಮ, ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸುವಂತಹದ್ದು. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವ ಕಾರ್ಯಕ್ರಮವೇ ಶುದ್ಧಿ ಪುಣ್ಯಾಹವಾಚನೆ. ಬ್ರಾಹ್ಮಣರೆಲ್ಲರೂ ಕೂಡ ಸ್ವಸ್ತಿ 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 ಎಂಬುದಾಗಿ ಹೇಳ್ತಾರೆ. ಆದ್ದರಿಂದ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹವಾಚನೆ ಎಂಬುದಾಗಿ ಕೂಡ ಇದನ್ನು ಕರೆಯುತ್ತಾರೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ತಾಯಿಯ ಎಡಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಇರುತ್ತದೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಕೂಡ ಸಮರ್ಪಣೆ ಮಾಡುತ್ತಾರೆ. ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನವನ್ನು ನಡೆಸಿಕೊಡುತ್ತಾರೆ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂಥ ಯಶತೆ ನರವತೆ ಭಾಗಸ್ತಂಜೋಗಸ್ವಾಹಾಗ್ನೇ ತ್ರೇಭ್ಯೋ ದೇವೇಭ್ಯ ಪುನಃ ಸ್ವಾಹಾ ಯಮನೆ ತ್ರೇಭ್ಯೋ ದೇವೇಭ್ಯೋ ದಕ್ಷಿಣ ಸ್ವಾಹಾ ವಿಶ್ವದೇವನೆ ತ್ರೇಭ್ಯೋ ದೇವೇಭ್ಯ ಪಶ್ಚಾತ್ ಸ್ವಾಹಾ ಮಿತ್ರಾವರೋಣನೇತ್ರೇಭ್ಯೋ ವಾ ವರುಣೇತ್ರೇಭ್ಯೋ ವಾ ದೇವೇಭ್ಯ ಉತ್ತರಸದ್ಧ ಸ್ವಾಹಾ ಸೋಮನೇತ್ರೇಭ್ಯೋ ದೇವೇಭ್ಯ ಉಪರಿಸದ್ಧೋ ಧ್ರುವಸ್ಮದ್ಧ ಸ್ವಾಹಾ ಯೇ ದೇವಾ ನೇತ್ರಾ ಪುರಸದತ್ತೇಭ್ಯ ಸ್ವಾಹಾ ಯೇ ದೇವಾ ಯಮನೇತ್ರ ದಕ್ಷಿಣಸದತ್ತೇಭ್ಯ ಸ್ವಾಹಾ ಯೇ ದೇವಾ ಸೋಮನೇತ್ರ ಉಪರಿಸದೋ ಧ್ರುವಸ್ಮದ್ಧೇಭ್ಯ ಸ್ವಾಹಾ ಅಗ್ನೇ ಸಹಸ್ರಪ್ರಧಾನ ಅಭಿಮಾದೇರಭಾಸ್ಯಾಂ ಉತ್ತರತ್ತರನ್ನರಾದೆ ಪಕ್ಷೋದಾಯಜ್ಞವಾಸೆ ದೇವಸ್ಯ ತ್ವಾಸವಿದು ಪ್ರಸವೇಶ್ವಿನೋರ್ಬಾಹುಭ್ಯಾಂ ಓಷ್ಟಾಹಸ್ತಾಭ್ಯಾಂ ಪಾವ್ಯಶೋರ್ವೇರ್ಯೇನ ಜಾಮಿ ಹತಜ್ಞ ರಕ್ಷಸ್ವಾಹಾ ರಕ್ಷಸಾಂ ತ್ವಾಮಧಾಯಾಮಧಿಕ್ಮರಕ್ಷೋ ಮುಷ್ಯತ್ವಾಮಧಾಯಾಮಮಾವಧಿಕ್ಮ ಯುಷಾಣಾದ್ವಾಜ್ಯಸ್ಯ ವೇತು ಸ್ವಾಹಾ
राष्ट्रममुष्मै देहे अर्थे दस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहार्थे दस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता ओजस्पते स्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहोजस्पते स्थराष्ट्रदाराष्ट्रममुष्मै दत्ता आपः परिवाहिने स्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहापः परिवाहिने स्थराष्ट्रदाराष्ट्रममुष्मै दत्ता अपां पतेरसिराष्ट्रदाराष्ट्रं मे देहि स्वाहापां पतेरसिराष्ट्रदाराष्ट्रममुष्मै देहि अपां गर्भोऽसिराष्ट्रदाराष्ट्रं मे देहि स्वाहापां गर्भोऽसिराष्ट्रदाराष्ट्रममुष्मै देहि सूर्यावर्चसस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा सूर्यावर्चसस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता सूर्यत्वचस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा सूर्यत्वचस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता प्रजाक्षितस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा प्रजाक्षितस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता पाशास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा पाशास्थराष्ट्रदाराष्ट्रममुष्मै दत्ता मान्धास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा मान्धास्थराष्ट्रदाराष्ट्रममुष्मै दत्ता शक्वारे स्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा शक्वारे स्थराष्ट्रदाराष्ट्रममुष्मै दत्ता जनभृथस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा जनभृथस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता विश्वभृथस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा विश्वभृथस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता श्रेष्ठास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा श्रेष्ठास्थराष्ट्रदाराष्ट्रममुष्मै दत्ता आपस्माराज्ञस्थराष्ट्रदाराष्ट्रममुष्मै दत्ता सम्मधो मतेर्मधो मतेभ्यः पृच्छन्तां महे क्षत्रियाय वन्दानाः अनाधृष्टा सेदतसहौजसा महे क्षत्रियाय दधतेः सविता त्वा प्रसवानाज्ञ सुमतामग्निर्गृहपातेनाज्ञ सोमो वनस्पतेनाम् बृहस्पतिर्वाच इन्द्रो ज्येष्ठ्याय रुद्रः पाशूनां मित्रस्वत्याय वरुणो धर्मापतेनाम् इमं देवा असपत्नज्ञसोमत्वं महते क्षत्राय महते ज्येष्ठ्याय ये मामुष्या पुत्रममुष्या पुत्रमस्ते विषे एष वः कुरवो राजेश वः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाग्रराजा सोमस्य त्वहेरस्य अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा ओष्णे स्वाहा बृहस्पतये स्वाहा
इंद्राय स्वाहा गजाय स्वाहा श्लोकाय स्वाहा घोषाय स्वाहा भगाय स्वाहा अर्यम्ने स्वाहा सवेतर्वप्रसव उत्पोनाम्यच्छुद्रेण पवित्रेण सूर्यस्य रश्मिभिः अने भ्रष्टमसि भाजो बन्धुत्वभोजा सोमस्य धात्रमसि स्वाहा राजस्वाहा सधमाधोऽत्युम्नेरापायेता अनाधृष्टा अपस्योवसानाः वत्स्यासु चक्रे वरुणसधस्थमपाग्निशिशर मातृतामास्वन्तः क्षत्रस्योल्बामसि क्षत्रस्य जरायवसि क्षत्रस्य नाभेरसि क्षत्रस्य योनेरसि इन्द्रस्य वार्त्रघ्रमसि त्वयायं वृत्रं वद्यान्मित्रस्यासि वरुणस्यासि रुजासि ध्रुवासि क्षुपासि पादेनं प्राञ्चं पादेनं प्रत्यञ्चं पादेनं तिर्यञ्चं दिग्धपादाम् आविर्मार्या आवित्तो अग्निर्गृहपादेरादित्ययन्द्रो आवित्तः पूषा विश्ववेदा आवित्तो मित्रावरुणो धृतौ रातौ आवित्तेत्या वा पृथिवे विश्वशम्भो आवित्तादितिरुषार्मा अवेष्टादन्तशोगा प्राजेमारोह गायत्रे त्वावतो तथन्तरज्ञसामत्रस्तोमसंवरतो ब्रह्मद्रवेणम् दक्षिणामारोह दृष्टत्वावतो बृहत्सामा पञ्चदशस्तोमाग्रेष्मरतो क्षत्रं द्रवेणम् प्रदेशे मारोह जगते त्वावतो वैरोपज्ञसामा सप्तदशस्तोमा वर्षारतुर्विद्रवेणम् देजे मारोहानुष्टुप्त्वावतो वैराजज्ञसामैकविज्ञसस्तोम शरदृत फलं द्रवेणम् ऊर्ध्वमारोहमङ्कस्त्वावतो शाक्वरैवते सामाने तृणवत्रयस्त्रिज्ञसौ त्वमो हेमन्तशिशिर ऋतो वक्षोद्रवेणम् प्रत्यस्तं नमोचेश्वराः सोमस्य त्विषेरसि तमेव मे त्विषद्भूयात् मृत्योः पाह्यो जोषि सहोऽस्यमृतमसि हिरण्यरूपा उषसो विहोक उभा इन्द्रावुदेद सूर्यश्च आरोहतं वरुणमित्रगर्भं ततश्चक्षधामदिदिन्दुदिं च मित्रोऽसि वरुणोऽसि सोमस्य त्वाद्युम्नेनाभिहिञ्जाम्यग्निर्भ्राजसा सूर्यस्य वर्चसा इन्द्रस्येन्द्रियेण मरुतामोजसा क्षत्राणां क्षत्रपतिरेध्यते दिव्योन्पाहे इमं देवा असपत्नज्ञसो वध्वं महते क्षत्राय महते ज्येष्ठ्याय महते जनराज्याय ममुष्या पुत्रममुष्या पुत्रमस्य विषे एष वः कुरवो राजेष वः पञ्चाला राजा
सोमोऽस्माकं ब्राह्मणानाग्रराजा प्रपर्वादस्य वृषभस्य पृष्ठान्नावश्चरन्ति स्वसि च योज्ञाः ता आववृत्रन्नभरागुदत्ता अहिं बुद्ध्रियमनुरीयमाणाः विष्णोर्विक्रमा विक्रान्तमसि विष्णोक्रान्तमसि प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्त्वमयज्ञस्याम पदयोरहीनाम् रुद्रयत्ते क्रविपरन्नाम तस्मै हुतमस्य मेष्टमसि स्वाहा इन्द्रस्य वज्रोऽसि मित्रावरुणयोस्त्वा प्रशास्त्वा प्रसिषायुनज्मे अव्याधाये त्वा स्वधाये त्वा ऋतफल्गो नः मरुताम्रसवेन जयापाममनसा समिन्द्रियेण माता इन्द्रते वयं दोर्वाशालयुक्तासो अब्रह्मता विदसामा तिष्ठारथमधियद्वज्रहस्तारश्मिन् एवयुवसेष्वष्मान् अग्नये गृहपादये स्वाहा सोमाय वनस्पतये स्वाहा इन्द्रस्येन्द्रियाय स्वाहा मरुतामोजसे स्वाहा पृथिवीमाधर्मामाहिग्सेर्मो अहं त्वाम् अग्रशस्योजषत्वसोरन्तरिक्षसद्धोधा वेदिषदते धर्धराणसत् ऋषद्वारसधृतसद्यो मसदब्ज गोजाऋतजा अद्रिजाऋतं बृहत् यया तस्यायोरस्यायोर्मेदे युङ्गासि वक्षो मेदये ऊर्जस्योर्जमये देहेन्द्रस्य वां बाहो वीर्यकृता उपावाहरामे स्योनासे सुषदासे क्षत्रस्य योनिरसे स्योनामासे दशुषधामासे दक्षत्रस्य योनिमासे निशासादधृतौ स्वा साम्राज्याय सुक्रतोः अभिभोरस्य नामेतास्ते पञ्चदिशः कल्पन्ताम् ब्रह्मज्ञस्त्वं ब्रह्मासे सवितासे सत्यप्रसभो वरुणोऽसि सत्यौजाः इन्द्रोऽसि विशोजा रुद्रोऽसि सुषेवाः प्रियङ्करश्रेयस्कर भूयस्कर इन्द्रस्य वज्रोऽसि तेन मे रथ्या अग्नः पृथर्धर्मानस्पतिर्जुषाणो अग्नः पृथर्धर्मानस्पतिः आद्यस्य हविषा वेद स्वाहा स्वाहा सूर्यस्य रश्म्यभराय तद्वग् स जातानां मध्यमेष्ठ्याय सवित्रा प्रासवित्रा सरस्वत्या वाचा वक्रारोपे पोष्टा पशुभिरिन्द्रेणास्मै
बृहस्पतिना ब्रह्मणा वरुणेन ओजसाग्निना तेजसा सोमेन राज्ञा विष्णुना देवतया दशम्यमै यज्ञं विष्णुमा प्रवाने अश्वेभ्यां वच्चस्व सरस्वत्यै वच्चस्वेन्द्राय सूत्रां न वच्चस्व वायो भूतः पवित्रेण प्रत्यं सोमो अतिश्रुतः इन्द्रस्य यज्ञसखा उविदङ्गयवामन्तो यवञ्चिद्यथादान्यानुपूर्वं वियोया इह हेषां कृणहि भोजनानि ये वर्षेष नमा उक्तिर्न जग्मुः उपयामगृहेतोऽस्यश्वेभ्यान्त्वा सरस्वत्यै त्वेन्द्राय त्वा सूत्रां न युवज्ञासुरामामश्विना नमो चासुरे स च विपिपानासो भस्पते इन्द्रं गर्भस्वामतम् पुत्रमेव पितरा अश्विनो भेन्द्रवधक्तां येर्यसनाभिः तत्स्वरामं व्यपेवश्चजेभ्यः सरस्वते त्वा माधवन्नभिष्णक् जाडः प्राथमं मनस्तत्त्वाय सविताभियाः अग्नार्जातर्णिजाय पृथिव्या अध्या भारत युक्तेन मनसा वयं देवस्य सवितस्सवे स्वर्गे यशक्या युक्त्वाय सविता देवान् स्वार्यता धिया दिवम् बृहज्योतिः करिष्यतः सविता प्रसोवादितान् युञ्जते मना उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः विहोत्रा दधेवयुना विजयन्महि देवस्य सवितः परिष्टुतिः वां ब्रह्मा भूर्यन्नमो धर्मिश्लोकयेत पथ्येव सूरे शृण्वन्त विश्वे अमृतस्य पुत्रा ये धामानि दिव्यानि तत्सुः यस्य प्रयाणमन्वन्वयद्ययर्देवा देवस्य महिमा नमोजसा यः पार्थिवानि विममे स एतसो रजाग्न्यसि देवस्य पितामहित्वना देवासवेद प्रसोव यज्ञं प्रसोव यज्ञपतिं भगाय दिव्यो गन्धर्वके तपोकेदं न पुनातु वाचस्पतिर्वाचन्नस्पदतु इमं देवसवितर्यज्ञं प्रणय देवो यज्ञ सखिविदग्ध सत्राजितं धनजितज्ञ स्वर्जितम् प्रजास्तोमज्ञ समर्थय गायत्रेण रथन्तरं बृहद्गायत्र वर्तने स्वाहा देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां पोष्णाहस्ताभ्याम् आददेव यत्र न छन्दसाङ्गिरस्वत्पृथिव्या सदत्थादग्निं पुरेयमङ्गिरस्वदाभरा
श्रेष्ठोभेन छन्दसाङ्गरस्वत् अभ्यरसे नार्यसे त्वया वयमग्निर्गसाघमघने त्वं सधस्थ आजाग्रतेन छन्दसाङ्गरस्वत् हस्ता आदाय सखिता बिभ्रदभृगैरन्यये अग्निर्जाधर्निचाय पृथिव्या अध्याभारदानुष्टभेन छन्दसाङ्गरस्वत् प्रदोर्तम् जन्मार्द्रवरेष्ठमनसम्पतम् दिविते जन्म परममन्तरिक्षे तवनाभिपृथिव्यामधियो निरुत इन्द्राधारासाभैवमस्मे यामे वृषन्वसो अग्निं दमस्मयुम् योगे योगे तवस्तारं वाजे वाजे हवामहे सखाय इन्द्रमूतये प्रतोर्वन्नेह्यवक्रामन्नसस्ते रुद्रस्य गानपत्यं मयो भोरेः कुर्वन्तरिक्षं मे स्वस्ति गौयोतिरभ यानि कृण्वन् भोष्णा सयुजा सह पृथिव्या सदस्थादग्नं वोरेह्य मङ्गिरस्वदाभरा अग्निं वोरेह्य मङ्गिरस्वदच्छ मोग्निं वोरेह्य मङ्गिरस्वद्भविष्यामः अन्वग्निरुषसामग्रामख्यदन्वहान् प्रथमो जातवेदोः अनसौर्यस्य पुरुत्रा च रश्मेन नुद्यावाः पृथिवी आतादन्था आगत्या वाज्यध्वानग् सर्वामृधो निदोनुत अग्न्यग् सधस्थ महत् चक्षुषा निचेकेशते आक्रम्य वाजन् पृथिवीमग्निमिच्च रुचा त्वम् भूभृत्वाय नो ब्रूहि यतः खडे मतं वयम् योस्ते पृष्ठं पृथिवी सधस्थमात्मान्तरिक्षज्ञ समुद्रो योनिः वीक्षाय चक्षुषा त्वमभितिष्ठपृतन्यतः उत्क्राममहते सौभागायास्मादास्थानां द्रविणोदाभाजिन् वयज्ञस्यामसो मतौ पृथिव्या अग्निं खणन्त उपस्थे अस्याः उदक्रमे द्रविणोदाभाज्यर्वाकस्वलोकज्ञ सुकृतं पृथिव्याम् ततः खणेम सुप्रदेशमग्निज्ञ स्फोरुहाना अधिनागामुत्तमम् आत्वा जघर्मि मनसा घृतेन प्रतिक्षयन्तं भुवनानि विश्वा प्रथुन्ते रश्चावयसा बृहन्तं व्यचेष्टमन्मे प्रभसन्दृशानम् अविश्वतः प्रत्यञ्चञ्जघर्म्य रक्षसा मनसा तज्जोषेत मर्यश्रे स्पृहयत्वर्णो अग्निर्नाभिमृशे तन्वाजर्भोराणः परिवाजापदे कविरग्निर्हव्यान्यक्रमेत् दधद्रत्नानि दासुषे परित्वाग्ने पुरं वयं विप्रज्ञसहस्य धीमहि
दृषद्वारणं दिवे दिवे भेत्तारं भङ्गुरवताम् त्वमग्नेभ्यस्तमासु सूक्ष्मनिस्त्वमद्य त्वमश्मानस्परे त्वं वनेभ्यस्त्वमोषदेभ्यस्त्वं नृपते जायसे शुचिः ॐ युञ्जानः प्रथमं मनः तत्त्वाय सविता धियः अग्निं ज्योतिः निचाय्येति निचाय्य पृथिव्याः अधि एति अभरत् युक्त्वाय मनसा देवान् सुवः यतः धिया दिवं बृहत् ज्योतिः करिष्यतः सविता प्रेति सुवातीतान् युक्तेन मनसा वयं देवस्य सवितुः सवे सुवर्गे यायेति सुवः गेयाया शक्यै युञ्जते मनः उत युञ्जते धियः विप्राः विप्रस्य बृहतः विपश्चितः वीति होत्राः दधे वयुना विदिति वयुना वित् एकः इत् मही देवस्य सवितुः परिष्टुतिरिति परिस्तुतिः युजे वां ब्रह्मा पूर्व्यं नमोभिरिति नमःभिः वीति श्लोकाः यन्ति पथ्या इवासूराः शृण्वन्ति विश्वे अमृतस्य पुत्राः एति ये धामानि दिव्यानि तस्थुः यस्य प्रयाणमिति प्रयाणम् अन्विति अन्ये इत् ययुः देवाः देवस्य महिमानम् अर्चतः यः पार्थिवानि विमम इति विममे सः एतशः रजागंसि देवः सविता महित्वनेति महित्वना देव सवितः प्रेति सुवा यज्ञं प्रेति सुवा यज्ञपतिमिति यज्ञापतिं भगाय दिव्यः गन्धर्वः केतपूरिति केतापूः केतं नः पुनातु वाचः पतिः वाचम् अद्य सुदाति नः इमं नः देवा सवितः यज्ञं प्रेति सुवा देवायुवमिति देवायुवं सखिविदमिति सखिविदं सत्राजितमिति सत्राजितं धनजितमिति धनाजितं सुवर्जितमिति सुवहाजितं ऋचा स्तोमं समिति अर्धय गायत्रेण रथन्तरमिति रथं तरं बृहत् गायत्रवर्तनीति गायत्रावर्तनी देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्यां पूष्णः हस्ताभ्यां गायत्रेण छन्दसा एति ददे अङ्गिरस्वत् अभ्रिः असि नारिः असि पृथिव्याः सधस्थातिति सधा स्थात् अग्निं पुरीष्यम् अङ्गिरस्वत् एति भर त्रैष्टुभेन त्वा छन्दसा एति ददे अङ्गिरस्वत् बभ्रिः असि नारिः असि त्वया वयं सधस्थ इति सधास्थे एति अग्निं शकेम खलितुं पुरीष्यं जागतेन त्वा छन्दसा एति ददे अङ्गिरस्वत् हस्ते आधायेत्या आधाय सविता बिभ्रत् अभ्रिं हिरण्ययीं तया ज्योतिः अजस्रम् इत् अग्निं खात्वी नः एति भरा आनुष्टुभेनेत्यानुस्तुभेन त्वा छन्दसा एति ददे अङ्गिरस्वत् इमाम् अगृह्णन् रशनां ततस्य पूर्वे आयुषि विदथेषु कव्या तया देवाः सुतम् एति बभूवुः ऋतस्य सामन् सरम् आरपन्तीत्या आरपन्ति प्रतूर्तमिति प्रातूर्तम् पाजिन् एति द्रवा वरिष्ठाम् अन्विति संवतमिति संवतम् दिवि ते जन्म परमम् अन्तरिक्षे नाभिः पृथिव्याम् अधीति योनिः युञ्जाथाम् रासभम् युवम् अस्मिन् यामे वृषन् वसु इति वृषन् वसु अग्निम् भरन्तम् अस्मयुमित्यस्मायुम् योगे योग इति योगे योगे तवस्तरमिति तवः तरम् वाजे वाज इति वाजे वाजे हवामहे
सखायः इन्द्रम् ऊतये प्रतूर्वन्निति प्रातूर्वन् एति इहि अवक्रामन्नित्यवाक्रामन् अशस्तीः रुद्रस्य गाणपत्यादिति गाणपत्यात् मयो भूरिति मयः भूः एति इहि उरु अन्तरिक्षम् अन्विति इहि स्वस्ति गव्यूतिरिति स्वस्ति गव्यूतिः अभयानि कृण्वन् पूष्णा सयुजेति सायुजा सह पृथिव्याः सधस्थादिति सधास्थात् अग्निम् पुरीष्यम् अङ्गिरस्वत् अच्छा इहि अग्निम् पुरीष्यम् अङ्गिरस्वत् अच्छा इमः अग्निम् पुरीष्यम् अङ्गिरस्वत् भरिष्यामः अग्निम् पुरीष्यम् अङ्गिरस्वत् भरामः अन्विति अग्निः उषसाम् अग्रम् अख्यत् अन्विति अहानि प्रथमः जातवेदा इति जाता वेदाः अन्विति सूर्यस्य पुरुत्रेति पुरुत्रेति पुरुत्रा च रश्मीन् एति द्यावा पृथिवी अन्विति द्यावा पृथिवी इति द्यावा पृथिवी एति तथा न आगत्येत्या आगत्य वाजी अध्वनः सर्वाः मृधः वीति धूनुते अग्निम् सधस्थ इति सधास्थे महति चक्षुषा नीति चिकीषते आक्रम्येत्या आक्रम्य वाजिन् पृथिवीम् अग्निम् इच्छा रुचा त्वम् भूम्या वृत्वाया नः ब्रूहि यतः खनामातम् वयम् द्यौः ते पृष्ठम् पृथिवी सधस्थमिति सधास्थम् आत्मा अन्तरिक्षम् समुद्रः ते योनिः विख्यायेति वीख्याय चक्षुषा त्वम् अभीति तिष्ठा पृतन्यतः उदिति ग्राम महते सौभगाय अस्मात् आस्थानादित्या आस्थानात् द्रविणोदा इति द्रविणः दाः वाजिन् वयम् स्याम सुमताविति सोमतौ पृथिव्याः अग्निम् खनिष्यन्तः उपस्थ इत्युपास्थे अस्याः उदिति अक्रमीत् द्रविणोदा इति द्रविणः दाः वाजी अर्वा अकः सः लोकम् सुकृतमिति सुकृतम् पृथिव्याः ततः खनेम सुप्रतीकमिति सुप्रतीकम् अग्निम् सुबहारुहाणाः अधीति नाके उत्तम इत्युत तमे अपः देवीः उपेति सृजा मधुमतिरिति मधुमतिः अयक्ष्माया प्रजाभ्य इति प्राजाभ्यः तासाम् स्थानात् उदिति जिहताम् ओषधयः सुपिप्पला इति सुपिप्पलाः जिघर्मि अग्निम् मनसा घृतेन प्रतीक्ष्यन्तमिति प्रतीक्ष्यन्तम् भुवनानि विश्वा पृथुम् तिरश्चा वयसा बृहन्तम् यजिष्ठम् अन्नम् रभसम् विदानम् एति त्वा जिघर्मि वतसा घृतेन अरक्षसा मनसा तत् जुषस्व मर्यश्रीरिति मर्या श्रीः स्पृहयद्वर्ण इति स्पृहयत् वर्णः अग्निः न अभिमृश इत्यभिमृशे तनुवा आजरहृषाणः परीति वाजपतिरिति वाजापतिः कविः अग्निः हव्यानि अक्रमीत् दधत् रत्नानि दाशुषे परीति त्वा अग्ने पुरम् वयम् विप्रम् सहस्या धीमहि धृषद्वर्णमिति धृषत् वर्णम् दिवे दिव इति दिवे दिवे भेत्तारम् भङ्गुरावत इति भङ्गुरावतः त्वम् अग्ने एजुभिरिति द्युभिः त्वम् आशुषुक्षनिः त्वम् अद्भ्य इत्यतभ्यः त्वम् अश्मनः परि त्वम् वनेभ्यः त्वम् ओषधीभ्य इत्योषधीभ्यः
आयुषः वनेषु दमे दम इति दमे ए सप्तारत्ना आदधानः अग्निः होता नीति ससादा यजीयान् ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिज्ञानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातभ्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः सुषस्तिभिरिति सुषस्तिभिः ऊर्ध्वः ऊस्विति नः ऊतये तिष्ठा देवः न सविता ऊर्ध्वः वाजस्य सनिता यत् अंजिभिरित्यंजिभिः वाघद्भिरिति वाघद्भिः विह्वयामः इति विह्वयामहे सः जातः गर्भः असि रोदस्योः अग्ने चारुः विभृत इति विभृतः ओषधीषु चित्रः शिशुः परीति तमागुंसि अक्तः प्रेति मातृभ्य इति मातृभ्यः अधीति कनिक्रदत् गाः स्थिरः भवा वीड्वङ्ग इति वीडु अङ्गः आशुः भवा वाजी अर्वन् पृथुः भवा सुषद इति सुसदः त्वम् अग्नेः पुरीशवाहन इति पुरीशवाहनः शिवः भवा प्रजाभ्य इति प्राजाभ्यः मानुषेभ्यः त्वम् अङ्गिरः मा द्यावा पृथिवी इति द्यावा पृथिवी अभीति शुशुचः मा अन्तरिक्षं मा वनस्पतीन् प्रेति एतु वाजी कनिक्रदत् नानदत् रासभः पत्वा भरन् अग्निं पुरीष्यं मा पादि आयुषः पुरा रासभः वा कनिक्रदत् सुयुक्त इति सुयुक्तः वृषणा रथे सः वा अग्निं पुरीष्यम् आशुः दूतः वहात् इतः वृषा अग्निं वृषणं भरन् अपा गर्भं समुद्रियम् अग्ने एति याहि यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्
नमः